ब्रह्मविचारसार परमामाद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां नत्वा सरस्वतीं देवीं शुद्धां पुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। ॐ शान्तिः शान्तिः शान्तिः। तर्हि धातोः विचारं वयं कृतवन्तः। यः अद्य स्मृतिस्मरणे इत्यस्य धातोः कर्मवाच्ये यथा रूपाणि भवन्ति तेषां विचारः कर्तव्यः। धातुर्वर्तते स्मृ। स्मृ सार्वधातुके यक् अग्रे ते प्रत्यय अस्ति लट् लकारस्य प्रथम पुरुषस्य। स्मृ धातुः यकि परे सति गुणविधानाय सूत्रं किं? केन सूत्रेण अत्र गुणः भवति? गुणोर्ति संयोगाद्योः इति सूत्रेण। गुणोर्ति संयोगाद्योः। संयोगादि ऋदन्तस्य धातुः रि धातुश्च गुणः स्यात्। शे यकि याद लिंगशु शेष प्रत्यय परे सति यक परे सति यादव आर्ध धातु के किति लिंगी परे सति संयोगादि ऋदन्तस्य धातुः गुणः भवति। केन सूत्रेण गुणः? गुणोर्ति संयोगाद्योः इत्यनेन सूत्रेण गुणे सति स्मर अग्रे यक प्रत्यय वर्तते। स्मर्यते स्मर्येते स्मर्यन्ते स्मर्यसे स्मर्येथे स्मर्यध्वे स्मर्ये स्मर्यामहे। लिट् लकारे धातुर्वर्तते स्मृ। लिट् लकारस्य प्रथम पुरुषस्य एकवचनस्य प्रत्ययः एष। लिटस्तजयो एष प्रत्यय वर्तते। स्मृ एष। अत्रापि गुणविधानाय सूत्रमेकं वर्तते। गुणस्तु प्राप्तः सार्वधातुकार धातुकयोः सूत्रेण, किन्तु एष प्रत्ययः कित् वर्तते? असंयोगात् लिट् कित् सूत्रेण कित् अस्ति? पूर्वं संयोगः वर्तते असंयोगः वा? अंगम संयोगान्तम् असंयोगान्तम्। स्मृ इति अंगम संयोगान्तम् असंयोगान्तम् अंगम। अंगस्य अन्ते कः वर्णः वर्तते? सः संयोगः अस्ति। तर्हि असंयोगान्तम् अंगम। असंयोगान्तात् अंगात् परः विहितः यः अपित लिट् प्रत्ययः सः कित्वत् भवति। तेन अत्र सार्वधातुकार धातुकयोः सूत्रेण प्राप्तगुणस्य तु किङ्गिति च सूत्रेण निषेधः भवति। किन्तु पुनः अत्र गुणविधानाय एकं सूत्रं वर्तते। न ऋतश्च संयोगादेः। ऋतश्च संयोगादेः। संयोगादि ऋदन्तस्य धातोः गुणः स्यात् लिटि। सप्तमाध्यायस्य चतुर्थपादस्य दशमक्रमाङ्कस्य सूत्रं ऋतश्च संयोगादेः। ऋतश्च संयोगादेः। ऋतश्च संयोगादेः। संयोगादेः ऋकारान्तस्य धातोः गुणः स्यात् लिटि इति सूत्रेण। सः लिट् किद् भवतु अकित् वा गुणः भवत्येव। तथा ऋच्छत्रीता तत्रैव एतत् सूत्रं वर्तते अग्रे पृष्ठे। तस्मात् पूर्वमेतत् सूत्रं ऋतश्च संयोगादेः। अनेन सूत्रेण गुणे सति स्मर् भवति। स्मर् ये लिटि धातुरनभ्यासस्य सूत्रेण द्वित्वे सति स्मर् स्मर्। हलादिशेषः शरपूर्वः खयः स न शर एव। अत्र खय नास्ति अपरे, अतः सकार एव अवशिष्यते। सस्मर् ये सस्मरे सस्मराते सस्मरिरे सस्मरिषे सस्मराथे सस्मरिड्वे सस्मरिध्वे सस्मरे सस्मरिवहे लुट् लकार वर्तते। अयं धातुः वर्तते स्मृ। अग्रे ता उपदेश अवस्थायाम् अयम् अजन्तः वर्तते। अनन्तरं यद्यपि किं भवति गुणः भवति वृद्धिर्वा भवति। गुणे सति वृद्धौ सत्याम् अयं धातुः यद्यपि हलन्तः भवति
किन्तु उपदेश अवस्थायाम् अयं धातुः अजन्तः वर्तते। अतः अत्र चिण्वद्भावः भवति एव। किं लिखितम् अत्र? उपदेशग्रहणात् चिण्वदिट्। उपदेशे यो अच री धातुः उपदेश अवस्थायाम् अच अन्त वर्तते, अजन्तः वर्तते। उपदेश अवस्थायां धातु अजन्तत्वेन इदानीं हलन्तत्वे अपि चिण्वद्भावस्य प्रवृत्तिर्भवत्येव। री ता इति स्थितिः। अत्र चिण्वद्भावेन किं भवति? पूर्वं गुणोऽपि कर्तुं शक्यते वस्तुदृष्ट्या। री ता अस्यामेव स्थितौ सार्वधातुकारधातुकयोः सूत्रेण गुणः अर्, अग्रे ता, सम्प्रति अर् इति अङ्गम्। एतत् अजन्तमस्ति वा? नास्ति, किन्तु उपदेश अवस्थायाम् इदम् अङ्गम् अजन्तम्। अतः चिण्वद्भावः भवत्येव। अत्र चिण्वद्भावेन अत उपधायाः सूत्रेण वृद्धिर्भवति। वृद्धौ सत्यं किं भवति? स्मार्, स्मृ, स्मृ ता, गुणे सति स्मर् ता, स्मर्। अर् अहम् उक्तवान्, रि धातोः विचारं वयं तु कृतवन्तः एव। तद् किं दोषेण आगतः रि धातोः मुखे उच्चारणं। स्मृ धातोः विचारः स्मर् ता इति स्थितिः। स्मर् ता अतोपधायाः सूत्रेण वृद्धौ सत्यां स्मार् चिण्वद्भावेन स इडागमः भवति। स्मारिता, स्मारितारौ, स्मारितारः, स्मारितासे, स्मारितासाथे, स्मारिताहे, स्मारितास्वहे, स्मारितास्महे। यस्मिंश्च पक्षे चिण्वद्भावः न भवति तस्मिन् पक्षे स्मृ धातुः ता वर्तते। सार्वधातुकार धातुकयोः सूत्रेण गुणः केवलं धातु अनिट् अस्ति। अतः आर्धधातुकस्य बलादेः सूत्रेण इडागमः न भवति। स्मर्ता, स्मर्तारो, स्मर्तारः, स्मर्तासे, स्मर्तासाथे, स्मर्ताद्वे, स्मर्तास्वहे, स्मर्तास्महे। लृट् लकारे चिण्वद्भाव पक्षे स्मार् इष्यते, स्मारिष्यते, स्मारिष्येते, स्मारिष्यन्ते। चिण्वद्भाव अभाव पक्षे स्मृ धातुः स्य वर्तते। रिद्धनोः से सूत्रेण किं भवति? इडागमः भवति। मूषकः अस्ति, अन्यः कोऽपि नास्ति। स्मृ अत्र किं भवति? रिद्धनः से सूत्रेण इडागमः भवति। सार्वधातुकार धातुकयोः सूत्रेण गुणः, आदिशप्रत्ययोः सूत्रेण शत्वं भवति। स्मरिष्यते, स्मरिष्येते, स्मरिष्यन्ते, स्मरिष्यध्वे, स्मरिष्ये, स्मरिष्यावहे, स्मरिष्यामहे। लोट् लकारः वर्तते। स्मृ धातुः यक् परे सति अत्र गुणः भवति गुणोर्ति संयोगाद्योः सूत्रेण। स्मर्यतां, स्मर्येतां, स्मर्यन्तां, स्मर्येतां, स्मर्यध्वं, स्मर्यै, स्मर्यावहै। अस्मर्यत, अस्मर्येताम्, अस्मर्यन्त, अस्मर्यथाः, अस्मर्येथाम्, अस्मर्यध्वम्, अस्मर्ये, अस्मर्यावहि, विधिलिङ्ग् लकारे स्मर्येत, स्मर्येयाताम्, स्मर्येरन्, स्मर्येथाः, स्मर्येयाथाम्, स्मर्येध्वम्, स्मर्येय, स्मर्येवहि, स्मर्येमहि। विधिलिङ्ग् लकारः समाप्तः। आश्रयलिङ्ग् लकारः चिण्वत् पक्षे वृद्धिर्भवति। स्मार् इशिष्ट, स्मारिशिष्ट, स्मारिशीयास्तं, स्मारिशीरन्, स्मारिशिष्ठा, स्मारिशीयास्तं, स्मारिशीध्वं, स्मारिशीध्वं, स्मारिशीय, स्मारिशीवहि, स्मारिशीमहि। चिण्वद्भाव अभाव पक्षे धातुः स्मृ अग्रे वर्तते शिष्ट, सीउट् सुट् तिथो त प्रत्ययः स्मृ शिष्ट। अत्र सार्वधातुकार धातुकयोः सूत्रेण गुणः प्राप्तः भवति। गुणः स्मृ शिष्ट अत्र गुणः भवति। प्राप्तः गुणः भवति न वा भवति इति प्रश्नः। उश्च सूत्रेण अत्र कित् वर्तते। रिवर्णात् परौ जलादिलिङ् सिचौ कितौ स्तस्तङ्गी सूत्रेण कित्वात् गुणः न भवति।
ऋषिष्ट यथा आसीत् ह्यः तथैव स्मृशिष्ट वर्तते। विचारं न कृतवन्तः वा सर्वे? स्मृशिष्ट स्मृशियास्तां स्मृशिरन् स्मृशिष्ठाः स्मृशियास्तां स्मृशिध्वम् स्मृशिध्वम् एकमेव रूपम्। स्मृशीय स्मृशिवहि स्मृशिवहि। लुङ् लकारे चिण् प्रत्यय वर्तते। अचुर्निति सूत्रेण वृद्धिर्भवति। स्मार् इ अस्मारी अस्मारी अत्र एकमेव रूपम्। अग्रे स्मृ सिच आताम् चिण्वद् भावपक्षे वृद्धिर्भवति। स्मार् इडागमोऽपि भवति। आदेशप्रत्यय सूत्रेण सिचः सकारस्य षत्वं भवति। अस्मारीषाताम् किं रूपम्? अस्मारीषाताम् अस्मारीषत अस्मारीषाः अस्मारीषाथाम् अस्मारिध्वम् अस्मारिध्वम् अस्मारिषि अस्मारिष्वहि। चिन्वद् भावपक्षस्य विचारोऽयम्। यस्मिन् पक्षे चिन्वद् भाव न भवति तस्मिन् पक्षे प्रथम पुरुषस्य दिव्यवचने स्थितिर्वर्तते अस्मृ सिच् आताम्। अडागम अस्मृ सिच् आताम्। अत्र गुणः प्राप्तः किन्तु गुणः स्यात् किमर्थं न स्यात्? कथं कित् वर्तते? कथं कित् वर्तते? चिन्तनं न कृतवन्तः अतः एव भवति। रिवर्णात् परौ झलादि लिङ् सिचौ सिच् नास्ति वा तत्र? कितौ स्तस्तङि केन सूत्रेण कित् भवति? सिच् उश्च सूत्रेण कित्वात् गुणनिषेधः भवति। केवलं सिचः सकारस्य षत्वम् आदेशप्रत्यययोः सूत्रेण अस्मृशाताम् अस्मृशत आदेश आत्मनेपदेष्वनतः अस्मृशत अस्मृथाः अस्मृशाथाम् अस्मृध्वम् अस्मृषि अस्मृष्वहि अस्मृष्महि। अग्रे स्मृ धातुः चिन्वद् भावपक्षे वृद्धिर्भवति। इडागमस्य त प्रत्ययः। अस्मारिष्यत अस्मारिष्येताम् अस्मारिष्यन्त अस्मारिष्यथाः अस्मारिष्येथाम् अस्मारिष्यध्वम् अस्मारिष्ये अस्मारिष्यावहि। यस्मिन् पक्षे चिन्वद् भाव न भवति तस्मिन् पक्षे सार्वधातुक धातुकार धातुकयोः सूत्रेण गुणः भवति। ऋद्धनोः से सूत्रेण इडागमः भवति। आदिशप्रत्यययोः अस्मरिष्यत अस्मरिष्येताम् अस्मरिष्यन्त स्मरिष्यथाः स्मरिष्येथाम् अस्मरिष्यध्वम् अस्मरिष्ये अस्मरिष्यावहि। अग्रे वर्तते स्रंसु अवस्रंसने धातुः। स्रंसु धातुर्वर्तते स्रंस्। अग्रे यक् स्रंसु इत्युक्ते भवति गिरणा पतनम् अयम् अर्थः वर्तते। अयं धातुः अकर्मकः अवस्रंसने तस्य तेन एव धातुना तस्य अर्थः भूजितः भवति बहुषु स्थलेषु तथैव पत्लि पत्तने पतने इति अस्ति। स्रंस् धातुः यक् वर्तते अग्रे ते प्रत्ययः अनिदितां हलोपधायाः नीति सूत्रेण उपधाभूतस्य नकारस्य लोपः भवति। किति किति प्रत्यये परे सति अनिदितस्य अनिदितः अनिदितः अङ्गस्य हलादेः अङ्गस्य यः उपधाभूतः नकारः तस्य लोपः स्यात्। किति किति प्रत्यये परे सति सूत्रेण लोपे सति स्रस्यते स्रस्यते एकमेव रूपम् अत्र धातु अकर्मक अस्ति स्रस्यते। लिट् लकारे येष् प्रत्ययः वर्तते। अनिदितम् अलुपधाया किति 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 प्रत्यय तु अस्ति एव न किति कित् प्रत्यय नास्ति अत्र। स्रंश् धातुः कः वर्तते? स्रंस् स्रंस्। अग्रे येष् प्रत्ययः स्रंस् एष्। अयम् एष् प्रत्यय कित् अस्ति अकित् पित् वा? पित् न कित् नास्ति अकित् नास्ति। कित् कथं न वर्तते? संयोगा लिट् कित् सूत्रेण कित् अस्ति न वा अयं प्रत्ययः किं स्रंस्
अस्ति कित् वर्तते कितना कितना अस्ति अन्ते संयोग वर्तते स्रंस् उपधाभूत नकारः अन्तिम सकारः उभयोः संयोगः वर्तते स्रंस् संयोगान्तम् अङ्गम् अतः असंयोगा लिट् कित् सूत्रेण प्रत्यय कित् नास्ति कित् न वर्तते अतः अनिदितां हलोपधाय की इति सूत्रेण उपधाभूतस्य नकारस्य लोपः न भवति तस्यैव द्वित्वं स्रंस् स्रंस् हलादिशेषः सस्रंस् सस्रंस् एष सस्रंसे इति रूपं सस्रंसे लिट् लकारे स्रंसिता धातु सेट् अस्ति शान्तेषु घसवसति द्वौ इडागम भवत्यार् धातुक सेड् बलादेः इतोपि सौविध्यम् अत्र वर्तते चिन्वद् भावस्य विषयः न वर्तते अत्र धातुः उपदेश अवस्थायाम् अजन्तः न वर्तते हन् ग्रह दृश् एतेषु अन्तर्भूतः नास्ति स्रंसिता स्रंसिता एकमेव रूपं स्रंसिष्यते लिट् लकारे लोट् लकारे स्रस्यतां लङ् लकारे अस्रस्यत विधिलिङ्ग् लकारे स्रस्येत स्रस्येत उपधानकारस्य लोपः यक् वर्तते परे कित् प्रत्ययः स्रंसिशिष्ट आश्रलिङ्ग् लकारे स्रंसिशिष्ट लुङ् लकारे कथं वर्तते तत्रैव अहम् ईषत् मोचयामि चेत् सर्वे अवरुद्धाः भवन्ति किं तावत् कठिनता स्रंस् धातुर्वर्तते चिण् प्रत्यय अग्रे अस्ति केवलं मेलनं कर्तव्यम् अस्रंसि अस्रंसि अस्रंसिष्यत लिङ् लकारे सम्पन्नः धातुः समाप्तः अग्रे टु नदी समृद्धौ धातुर्वर्तते समृद्धिः सम्पन्नता अयमपि धातुः किं भवति अकर्मक एव भवति नन्दयति इति नन्दनः निजन्ते कृते सति अयं सकर्मकः तथैव तु स्रंस् धातुरपि णिचि कृते सति सकर्मक भविष्यति तर्हि तस्य रूपाणि स्रंस्यते स्रंस्येते स्रंस्यन्ते इत्यनेन प्रकारेण भविष्यन्ति इदितस्तु अयं धातु इदित् वर्तते तु नदी अत्र ह्रस्व सहित संज्ञा वर्तते तेन यकी परे सति अनिदितां हलः हल उपधाया की इति सूत्रेण उपधानकारस्य लोपः भवति अयं धातु इदित् वर्तते अनिदित् नास्ति अतः उपधानकारस्य लोपः न भवति नन्द्यते एकमेव रूपम् अकर्मकत्वात् नन्द्यते लिट् लकारे नन्द नन्द ननन्द ननन्दे नन्दिता नन्दिष्यते नन्द्यताम् अनन्द्यत नन्देत नन्दिशिष्ट अनन्दी अनन्दिष्यत सुनदी समृद्धौ धातुः समाप्तः अग्रे यज देवपूजा संगतिकरणदानेषु अर्थत्रयं देवपूजा संगतिकरणं दानम् इति धातु तु सकर्मकः वर्तते देवपूजां देवपूजा इत्यस्मिन् अर्थे तु अकर्मकः भविष्यति यतः धात्वर्थेन उपग्रहात् उपसंग्रहात् पूजायाः कर्म देव वर्तते तस्य धातु अर्थे एव समावेशः भवति देवपूजा अस्मिन् अर्थे यज धातुः किं भवति अकर्मकः वस्तुदृष्ट्या पूजनमेव अर्थः यजति विष्णुं यजति श्रीकृष्णं यजति रामं यजति इति अर्थः भवति तत्र पूजनम् अयम् अर्थः यज धातुः द्वितीय अर्थः वर्तते संगति पूजा अर्थः किन्तु देवता पूजायाम् एव तस्य प्रयोगः हाँ यज धातुः विशिष्ट पूजायां देवातिरिक्त मनुष्यादीनां पूजार्थे तस्य प्रयोगः वस्तुदृष्ट्या न स्यात् इति अत्र पूजनं किं कश्चन वर्तते ज्येष्ठः महात्मा वर्तते तस्य प्रणामेव पूजनम् अतिरिक्तं पूजनं तत्र पादक्षालनम् इत्यादिकं न भवति यदि महात्मदृष्ट्या भवति तदा सः भिन्नः विषयः
भगवान् च महात्मा च अनयोः भेदः नास्ति तद्दृष्ट्या यज धातोः तत्रापि प्रयोगः। किन्तु वस्तुतः यज धातोः प्रयोगः देवानां पूजा अर्थे एव भवति। यजनं तु देवानां न तु मनुष्यादीनां। हाँ, पूजनं मनुष्यादीनाम् अपि भवितुं शक्नोति। पूजयति धातुः अर्थः मातरं पूजयति पितरं पूजयति इति तत्र भवति, किन्तु मातरं यजति पितरं यजति इति न। भगवद्दृष्ट्या यजति भवतु नाम, किन्तु तथैव केवलं शरीरदृष्ट्या यजनं न समीचीनं। तत्र अर्थदृष्ट्या देवपूजा अर्थे वर्तते यज धातुः। सङ्गतिकरणम् इत्यस्मिन् अर्थे, अस्मिन् अर्थे अपि अयम् आकर्मकः भविष्यति। सङ्गति इति कर्म तत्रैव अन्तर्भूतं। दानम् इत्यस्मिन् अर्थे भवति अयं सकर्मकः। दानम् इत्युक्ते हविस्सामग्र्यादीनां देवतार्थं समर्पणं, तस्मिन् अर्थे भवति अयं सकर्मकः यज धातुः। कर्मणि लकाराः भविष्यन्ति अस्मात्। यज यक् वर्तते, अग्रे ते प्रत्ययः, यज धातोः सम्प्रसारणं भवति। अत्र यकि परे सति यज धातोः सम्प्रसारणविधानाय सूत्रं वर्तते वचिस्वपि यजादीनां किति। वचिस्वपि यजादीनां यजिर्वपिर्वहिश्चैव वसिर्वे वे इत्यपि वें श्वयति चेति यजाद्यास्युरिमेनव। तृतीयं पादं किमपि अस्ति, तृतीयः पादः। यजादिषु वर्तते, यज प्रथमः एव धातुर्वर्तते यजादिकथनेन। अतः अत्र किं भवति, सम्प्रसारणं। केन सूत्रेण सम्प्रसारणं, हस्तः अधः स्थापय। सम्प्रसारणं केन सूत्रेण, अनेन सूत्रेण भवति। वचिस्वपि यजादीनां किति, अनेन सूत्रेण भवति सम्प्रसारणं। तृतीयपादः वदवसौ हयतिश्चैव स्मृता नव यजादयः। सः भिन्नः वर्तते पाठयितोपि। भेवदि श्वयतिश्चेति, भेवदि श्वयतिश्चेति यजाद्यास्युरिमेनव। यजिर्वपिर्वहिश्चैव वसिर्वे वे इत्यपि भेवदि श्वयतिश्चेति यजाद्याः स्युरिमेनव इति तत्र भिन्नः पाठः स्यात्। अस्तु, अत्र सम्प्रसारणे सति यज धातोः यकारस्य स्थाने इकारः भवति। सम्प्रसारणाच्च सूत्रेण पूर्वरूपे सति इज्जते, इज्येते, इज्जन्ते। मया विष्णुः इज्जते, मया भगवान् इज्जते। इज्जसे, इज्जेथे, इज्जद्वे, इज्जे। अहं भक्तः इज्जे, इज्जे, इज्जावहे, इज्जामहे इति। अत्रापि तथैव भगवद्दृष्ट्या इज्जे। लिट् लकारे धातुर्वर्तते यज्, येष् वर्तते अग्रे प्रत्ययः, कित् अस्ति, सम्प्रसारणं भवति। इज् सम्प्रसारणं केन सूत्रेण, वचिस्वपि यजादीनां किति सूत्रेण। पूर्वं सम्प्रसारणं भवति, सम्प्रसारणं तदाश्रयं च कार्यं बलवत्। इज् तस्य लिटि धातुरनभ्यासस्य सूत्रेण द्वित्वे सति इज्, इज् हलादिशेष इज्, दीर्घे सति ईज्, एष्, ईजे, ईजाते, ईजिरे, ईजिषे, ईजाथे, ईजिद्वे, ईजे, ईजीवहे, ईजीमहे। लुट् लकारे ता वर्तते, धातु सेट् अनिट् वा, अकः सवर्णे दीर्घः सूत्रेण। सम्प्रसारणाच्च सूत्रं किं करोति, पूर्वरूपं तत्तु अग्रिमं यद् वर्तते तत् पूर्वरूपं भवति। पश्यतु स्थितिः कीदृशी। यज धातुः सम्प्रसारणं कस्य वर्णस्य स्थाने भवति, यकारस्य स्थाने। यकारस्य स्थाने सम्प्रसारणे सति इत्युक्ते यकारस्य स्थाने इकारः भवति। किम् अवशिष्टं तत्र यज धातोः, अज्, अज् अवशिष्टं। यकारस्य स्थाने इकारः अज्, तत्र यः अकारः वर्तते स भवति सम्प्रसारणाच्च सूत्रेण पूर्वरूपः। सम्प्रसारणात् परः
यः अच् वर्तते स पूर्वरूपः भवति। इज् इति जातम्, इज् इज् तत्र कथं सम्प्रसारणाच्च सूत्रेण पूर्वरूपतायाः प्रसङ्गः? इज् इज् ईज् किं भवति? इज् इज् हलादिशेषः सूत्रेण इकार अवशिष्यते, सवर्णदीर्घे सति ईज् ईजे ईजाते ईजे। लुट् लकारे धातुर्वर्तते यज् ता व्रश्च भ्रश्च सृज मृज यज राज भ्राज शशां शः सूत्रेण षत्वं भवति। अष्टुनाष्टु सूत्रेण ष्टुत्वं यष्टा यष्टारौ यष्टार यष्टासे। लृट् लकारे धातुर्वर्तते यज् स्य अस्ति परे व्रश्च भ्रश्च सूत्रेण षत्वं षड्होकहस्य सूत्रेण कत्वम् आदेशप्रत्ययो सूत्रेण षत्वं यक्षते यक्षेते यक्षन्ते। अनेन प्रकारेण लोट् लकारे इज्जताम् इज्जेताम् इज्जन्ताम्। लङ् लकारे ऐज्जत ऐज्जेताम् ऐज्जन्त। विधिलिङ् लकारे इज्जेत इज्जेयाताम् इज्जेरन् इज्जेथाः इज्जेयाताम् इज्जेध्वम् इज्जेय इज्जेवहि इज्जेमहि। श्रीलिङ् लकारे यज धातुः सियुट् वर्तते, धातु अनिट् अस्ति, अत्र कित् नास्ति सियुट् प्रत्ययः, तेन व्रश्च भ्रश्च सूत्रेण षत्वमेव भवति, सम्प्रसारणं न भवति। यश् षड्होकहसि आदेशप्रत्यययोः यक्षीष्ट यक्षीष्ट यक्षीयास्तां यक्षीरन् यक्षीष्ठाः यक्षीयास्तां यक्षीध्वम् यक्षीय यक्षीवहि। लुङ् लकारे धातुर्वर्तते यज् चिण् प्रत्ययः अयाजी पदावृद्धिर्भवति अयाजी अयक्षाताम्। अग्रे सिच अस्ति, व्रश्च भ्रश्च सूत्रेण षत्वं षड्होकहसि सूत्रेण कत्वम् आदेशप्रत्यययोः सूत्रेण अयक्षाताम् अयक्षत अयष्ठाः अयक्षाताम्। किं रूपम्? भ्रष्ट भ्रष्ट सूत्रेण षत्वं झलां झष् झषि सूत्रेण डत्वम्। अग्रे वर्तते इणः षिध्वं लुङ् लिटां किं तत्र वर्तते यश् ध्वं यड् ध्वं अष्टुनाष्टु सूत्रेण ष्टुत्वं भवति, ध्वं प्रत्ययः वर्तते यड् ध्वं ज्ञातं न वा एतत् सर्वं? पुनः ध्यानं दत्त्वा शृण्वन्तु। अयज् सिच् ध्वं सिचः सकारस्य धिच सूत्रेण लोपः भवति, स्थितिर्वर्तते सम्प्रति अयज् ध्वं व्रश्च भ्रश्च सूत्रेण जकारस्य स्थाने षत्वं भवति मूर्धन्यषकारः। तदनन्तरं ष्टुनाष्टुः सूत्रेण ध्वं प्रत्ययस्य धकारस्य स्थाने ढकारादेशः भवति अयश् ध्वं। तदनन्तरं झलां झष् झषि सूत्रेण किं भवति मूर्धन्यषकारस्य स्थाने डकारादेशः भवति अयड्ध्वं। किं रूपम्? अयड्ध्वम् अयक्षि अयक्ष्वहि अयक्ष्महि अयक्षत अयक्षेताम् अयक्षन्त अयक्षथाः। अनेन प्रकारेण सम्पन्नयज धातुः अग्रे वर्तते तनुविस्तारे धातुः। अयमपि धातुः सेट् अस्ति, अतः कर्मवाच्ये लकाराः भवन्ति। तन् धातुः यकीकृते सति तन् धातुः आकार अन्तादेश विधानाय विकल्पेन आकार अन्तादेश विधानाय सूत्रमिदं प्रवर्तते। तनोतेर्यकि तनोतेः षष्ठी विभक्तेः एकवचनं, यकि सप्तमी विभक्तेः एकवचनं। तनोतेः ष्टिप् निर्देशः वर्तते। तनुविस्तारे धातोः आकार अन्तादेशः वा स्यात्, अस्य धातोः विकल्पेन आकार आदेशः स्यात् अन्तादेशः स्यात्। अन्तादेशलेखनस्य नास्ति आवश्यकता, आलोन्त्यस्य परिभाषां योजयित्वा तत्र लिख्यते। वस्तुदृष्ट्या यदि आकार आदेशः विहितः चेत् सः अन्तिमस्य अलः स्थानेरेव भवति, स्थाने एव भवति। तन् तस्य नकारस्य स्थाने अलोन्त्यस्य परिभाषया आकारादेशः भवति, विकल्पेन भवति। यस्मिन् पक्षे आकारादेशः भवति
तस्मिन् पक्षे तन् नकारस्य स्थाने आकार आगच्छति त आ अग्रे य वर्तते सार्वधातुके यक् प्रत्ययस्य सवर्णदीर्घः भवति तायते तायते तायेते तायन्ते तायसे तायेथे तायध्वे तायेतायावहे तायामहे यस्मिन् पक्षे आकारादेश न भवति तस्मिन् पक्षे तण्यते तण्येते तण्यन्ते तण्यसे तण्येथे तण्यध्वे तन्यावहे तन्यामहे लिट् लकारे धातुर्वर्तते तन् एष् प्रत्यय वर्तते किं भवति अत्र तन् तन् लिटि धातुरनभ्यासस्य सूत्रेण द्वित्वे सति तदनन्तरं ततन् ए त्वाभ्यासलोपकरणाय किं सूत्रम् अत एक हल मध्ये आदेशादेर् लिटि सूत्रेण एत्वं भवति अभ्यासस्य लोपः भवति तेन ए तेने तेनाते तेनिरे तेने ब्रह्म हृदय आदि कवये मुह्यन्ति यत्र यत् सूरयः तेने विस्तारितवान् इति। तेने तेनिवहे तेनिमहे लुट् लकारे तनिता तनितारो तनिष्यते तनिष्येते तनिष्यन्ते तायतां तायेतां तायन्तां तन्यतां तन्नेतां तन्यन्तां लङ् लकारे अतायत अतायेताम् अतायन्त अतन्यत अतन्नेताम् अतन्यन्त तायेयातां तायेरन् तन्नेत तन्नेयातां तन्नेरन् आश्रयलिङ्ग लकार इदानीं तनिशीष्ट तनिशीयास्तां तनिशीरन् अग्रे अतनि अतानि चिणि परे सति किं भवति अतानि सिचः लुग् भवति वा तनोत्यादि गणपठितात् धातोः किं भवति से सिचि कृतकृत नै तत्र तनादिगणे किमपि सूत्रमासीत् सिच् प्रत्ययस्य लोकविधानाय वा कस्य लोकविधानाय तनादिभ्यस्तथासोः तनादे सिचः वा लुक् स्यात् तथासोः अथास् प्रत्यये परे सति तथैव तु न उक्तं कर्तृवाच्ये एव अतः लुक् भवितुं शक्नोति किन्तु एकवचने तु चिण् वर्तते एकवचने चिण् अस्ति किन्तु थास् प्रत्यये परे सति तत्र रूपद्वयं भवितुं शक्नुवन्ति भवितुं शक्नुतः अतानि तनिशाताम् अतनिशत अतथाः अतथाः अत्र तण धातुनकारस्य लोपः भविष्यति तनादेस् तनादिभ्यस्तथासोः इति सूत्रेण लोप सिचः विकल्पेन लुक् भवति सिचः लुकि सति किं भवति अतन् अग्रे थास् वर्तते अतन् थास् तदनन्तरं तन् इत्यस्य अन्तिमस्य नकारस्य लोपः अनुदात्तोपदेशवणति तनोत्यादीनाम् अनुनासिक लोपो झलिकीति किन्तु सः सिच् किद्गित् कथं वर्तते इति अपि वर्तते न वा शङ्का किति गिति सत्येव तत्र लोपः भविष्यति वतन् थास् तत् थास् प्रत्यय किं सार्वधातुकमपि सूत्रेण गित्वत् वर्तते कितिङ्गिति प्रत्यय परे सति किं भवति अनुदात्तोपदेशवणति तनोत्यादीनाम् अनुनासिक लोपो झलिकीति अतथाः अतनिष्ठाः रूपद्वयं विकल्पेन लुक् भवति अतनिशाथाम् अतनिध्वम् अतनिषि अतनिष्वहि अतनिष्यत अतनिष्येताम् अतनिष्यन्त समाप्तः तण धातुः अग्रे तप धातुर्वर्तते तप धातुः यक् भवति अग्रे तप्यते अयमपि अकर्मकः यदि तपति तपः करोति धातुः अन्तः एव कर्म लिप्तमस्ति तत्र धात्वर्थेनोपसंग्रहात् तपति तपधातोः का अर्थः संतापे तापयति अयम् अर्थः भवेत् चेत् सकर्मकः सः सूर्यः तपति अग्निः तपति तपति इत्युक्ते तापयति संतापयति अयम् अर्थः भवति तदा तु सः धातुः सकर्मकः वर्तते स्वयं तप्तः भवति तदा तु अकर्मकः अतः
सकर्मकत्वमपि अस्मिन् भवितुं शक्नोति, कर्मवाच्ये लकारः भवितुं शक्नुवन्ति अत्र तपधातोः। तप्यते तप्येते तप्यन्ते। तप्यन्ते लिट् लकारे तप तप ततप तेपे तेपाते तेपिरे धातुः सेट् अनिट् वा आप छुप क्षिप तप तिप त्रिप द्रिप लिप्य लुप् वप् शप् स्वप् सृपस् त्रयोदश धातुः अनिट् वर्तते। इडागमो तु न भवति, चिण्वद् भावोऽपि न भवति। तप्ता तप्तारौ तप्तारः। लृट् लकारे तप्स्यते तप्स्येते तप्स्यन्ते तप्यतां तप्येतां तप्यन्ताम् अतप्यत अतप्येतां तप्सि तप्येत तप्येयातां तप्येरन् तप्सीष्ट तप्सीयास्तां तप्सीरन्। लुङ् लकारे चिण् भवति, किन्तु अत्र सूत्रेण चिण् प्रत्ययस्य निषेधः क्रियते। तप धातोः विहितः च्लि प्रत्ययः तस्य स्थाने चिण् न स्यात्। कर्मकर्तृप्रक्रियायाम् अथवा अनुतापे अर्थे गम्यमाने सति पश्चात्तापः अर्थः यदि बोध्यमानः वर्तते चेत् तप धातोः विहितस्य च्लि प्रत्ययस्य स्थाने चिण् आदेशः न भवति। अनयोः अर्थयोः मध्ये कश्चन अर्थः बोध्यमानः चेत् इत्युक्ते कर्मकर्तृवाच्ये अस्य प्रयोगः स्यात् इत्युक्ते कर्मकर्तृवाच्यं किं तस्य विचारं वयं करिष्यामः। अग्रिमा प्रक्रिया कर्मकर्तृप्रक्रिया वर्तते, ततोपि अहम् इदानीं वदिष्यामि एव। कर्मकर्तरि तथा च पश्चात्तापे अर्थे गम्यमाने सति एव किं भवति, तपधातोः विहितस्य च्लि प्रत्ययस्य स्थाने चिण् भावकर्मणोः सूत्रेण चिण् आदेशः न भवति, अपितु सिच् एव भवति। सूत्रं वर्तते तपोनुतापे च तपः पंचमी विभक्ते एकवचनम्, अनुतापे सप्तमी विभक्ते एकवचनं च इति अव्ययम्। तपः च्लेश्चिण् न स्यात्, तपधातोः विहितस्य च्लि प्रत्ययस्य स्थाने चिण् आदेशो न स्यात्। कदा? कर्मकर्तृप्रक्रियायां। तथा च अनुतापे अर्थे गम्यमाने सति पश्चात्ताप अर्थः भवति। कदाचन वयं किमपि निषिद्धं कर्म आचरितवन्तः कृतवन्तः, अनन्तरं पश्चात्तापः भवति, रे अहं किमर्थम् एतत् कर्म कृतवान् इति आयाति न वा, पश्चात्तापः भवति न वा। मृत्युसमये किम् अहं पापम् अकरवं, किम् अहं पुण्यं न अकरवम् इति पश्चात्तापः भवति। तस्मिन् काले दुःखं भवति, यमस्य दूताः तत्र अस्माभिः दृश्यन्ते, वयं तान् पश्यामः, तदा भयं भवति, ते भयम् उत्पादयन्ति, तदा तत्र तस्मिन् काले पश्चात्तापः भवति। अहं पूर्वं पुण्यं किमर्थं न कृतवान् इति तत्र पश्चात्तापः। तस्मिन् अर्थे यदि अयं धातुर्वर्तते चेत् च्लि प्रत्ययस्य स्थाने चिण् आदेशः न भवति। पूर्वं यद् अस्माकं विचारः आसीत् तं वयं समापयामः। तत् पश्चात्तापार्थः न वर्तते, कर्मकर्तृप्रक्रिया न वर्तते चेत् चिण् तु भवत्येव। अतापि किं रूपं भवति तदा? अतापि अतप्साताम् अतप्सत अतप्थाः। झलो झलि सूत्रेण सिचः लोपः भवति। अतप्थाः अतप्साथाम् अतप्ध्वम् अतप्ध्वम् झलां जशोन्ते झलां जश् झषि अतप्ध्वम् अकारस्य स्थाने बकार भवति। अतप्ध्वम् अतप्सि अतप्स्वहि अतप्स्महि अतप्स्यत अतप्सेताम् अतप्स्यन्त। इदानीं प्रकृतविषये आगच्छन्तु। कर्मकर्तृप्रक्रियायाः विचारः तु अत्र न दत्तः, केवलम् अनुतापे अर्थे गम्यमाने सति किं भवति, अस्मात् धातोः च्लि प्रत्ययस्य स्थाने चिण् आदेशः न भवति। यथा तत्र उदाहरणं दत्तम्, अन्वतप्त पापेन, अन्वतप्त पापेन कर्मकर्तृप्रक्रिया वर्तते। किं तत्र कर्मवाच्यता वर्तते, कर्मवाच्यता कर्म अनुसारेण यत्र क्रिया भवति। अत्र कर्म किम् अस्ति जानन्ति भवन्तः? अन्वतप्त पापेन अत्र कर्म किं? पुरुषः।
अत्र पञ्चक्रमाङ्कस्य टिप्पणी वर्तते, तस्यां पश्यन्तु। पूर्वम् एतत् वाक्यं कीदृशमासीत् कर्तृवाच्ये? पापम् इत्युक्ते किल्बिषं कर्तृपुरुषम् अन्वताप्सीत्। पापं कर्तृपुरुषम् अन्वताप्सीत् इत्युक्ते पाप ने करने वाले पुरुष को तपाया, पापं कर्तारं संतापितवान्। अयम् अर्थः वर्तते अस्य कर्तृवाच्ये एतादृशं वाक्यं। तत्र कर्मवाच्ये किं भवति? कर्ता कः वर्तते? पापं कर्तृपुरुषम् अन्वताप्सीत्। वदतु, कर्ता कः अस्ति अत्र? कर्तृपुरुष ए, पाप पापं कर्ता वर्तते। कर्तृपुरुषम् इति तु कर्म वर्तते। तर्हि कर्मवाच्ये कर्तरि का विभक्तिर्भवति? तृतीया भवति। अतः पापेन कर्तरि तृतीया। पापमेव कर्म। कर्तारः सर्वदा चेतनाः एव सन्ति वा? जडः कर्ता वर्तते कदाचन? एकं वाक्यं वदतु यत्र जडः कर्ता वर्तते। पुष्प अस्ति। हाँ, पुष्पमस्ति, घटः नश्यति इति, विद्युत् प्रकाशते, भवति तत्र। जडः अपि कर्तारः भवन्ति। पापम् इति कर्ता वर्तते अत्र। कर्तरि तृतीया विभक्तिर्भवति। पापेन, पापेन कर्म किमस्ति? पुरुष, कर्तृपुरुष कर्म वर्तते। तर्हि कर्मणि का विभक्तिः? प्रथमा। पापेन पुरुषः। इदानीं तपधातोः कः अर्थः वर्तते? अनुताप, अनुपसर्गपूर्वकः तपधातोः अर्थः वर्तते। अनुपसर्गपूर्वकस्य तपधातोः अर्थः कः? अनुतापः। अनुताप अर्थे अस्मात् धातोः च्लि प्रत्ययस्य स्थाने चिण् न भवति। तर्हि स्थितिर्वर्तते अनु अतप त प्रत्ययः चिण् न भवति, तर्हि सिज् भवति। अतप सिच् त, सिचः सकारस्य लोपः झलो झलि सूत्रेण। अतप त, अतप त पृष्ठे वर्तते अनु, अन्वतप्त। पापेन पुरुषः अन्वतप्त। अनुताप अर्थः आसीत्, अतः अत्र च्लि प्रत्ययस्य स्थाने चिण् आदेशः नाभूत् इति। कर्मणि अयं प्रत्ययः प्रदर्शितः। भावे अपि अयं प्रत्ययः प्रदर्शितः अस्ति। भावे यदि भवेत् तदा पापेन पुंसा अन्वतप्त। तत्र भाववाच्य किं भवति? कर्म तु नास्ति एव, तर्हि तत्र कर्ता एव वर्तते। तस्मिन् अर्थे पापं कर्ता न, पापी पुरुषः कर्ता। पापी पुरुषः कर्ता वर्तते, तर्हि कर्तरि तृतीया विभक्तिर्भविष्यति। पापेन पुंसा अन्वतप्त। पापेन पुंसा अन्वतप्त। सिद्धान्ते दत्तमस्ति, तस्य अर्थः लिखितः वर्तते। परिणामम् असमीक्ष्य सहसा किञ्चित् अकृत्यं कृत्वा पश्चात् दुःखम् अन्वभवत्। परिणामस्य विचारम् अकृत्वा किञ्चित् विचित्रं कार्यं कृतं कुर्वन्ति जनाः। किमपि यद् न कर्तव्यं तत् कार्यं कुर्वन्ति, घृणितं कार्यं भवति, अनन्तरं ते अपि पश्चात्तापं कुर्वन्ति एव, किन्तु कार्यस्य आचरणसमये परिणामस्य विचारं न कृतवन्तः। परिणामम् अविचार्य अकस्मात् किञ्चित् अकृत्यं कृत्वा तदनन्तरं पश्चात् दुःखम् अन्वभवत्। पुरुषः किं करोति? अनन्तरं दुःखम् अनुभवति वा अनुभूतवान्। पापेन पुंसा अन्वतप्त इति अर्थः भवति। पापी पुरुषः सन्तप्तः अभवत् इति अर्थः अस्य। पापेन तत्र पापम् इत्युक्ते पापं नास्ति, पापम् अस्य अस्ति इति पापं। तत्र पापशब्दस्य अर्थः पापी इति वर्तते। पापेन पुंसा पुरुषस्य तद्विशेषणम्। अन्वतप्त भाववाच्ये एतादृशं भवति अनुताप अर्थे गम्यमाने सति। कर्मकर्तृप्रक्रियायाः तु उदाहरणम् अत्र वर्तते। तपः तपस्तपः कर्मकस्यैव एकं सूत्रं वर्तते। कर्मवत् कर्मणा तुल्यक्रियः इति एतस्मात् सूत्रात् अनन्तरं तपधातोः यः कर्म वर्तते,
तपः कर्मकस्यैव तपः कर्म वर्तते यस्य तपधातोः तत्र किं भवति कर्मवद् भावः भवति तपधातोः यः कर्म वर्तते तत्र किं भवति तपधातोः यः कर्ता वर्तते तत्र कर्मवद् भावः भवति कर्तरि कर्मवद् भावः इदानीं स्पष्टतया अवबोधः न भवेत् भवतां ततोपि उदाहरणं तत्र दास्यते ग्रन्थकारेण काष्ठं भिद्यते स्वयमेव चैत्रः काष्ठं भिनत्ति इति वर्तते वाक्यं किन्तु कदाचन किं भवति क्रियायाम् अत्यन्तसारल्यस्य बोधनं कर्तव्यं सरलतायाः बोधनं कर्तव्यं चेत् तत्र यः कर्म वर्तते स एव कर्ता भवति कर्म एव किं भवति कर्ता भवति चैत्रः काष्ठं न भिन्नति काष्ठं स्वयमेव भिद्यते काष्ठं स्वयमेव भिन्नं भवति काष्ठं कर्म आसीत् किन्तु इदानीं कर्ता अभवत् यदा तत् काष्ठं कर्ता भवति ततोपि तत्र कर्मवद् भावः भवति किं भवति कर्मवद् भावः इत्युक्ते कर्मवाच्ये यथा क्रिया कर्म अनुसरति क्रिया कर्मणः अनुसरणं करोति तथा च कर्मवाच्ये धातोः आत्मनेपदं भवति यक् भवति तादृशानि एव कार्याणि अत्रापि भवन्ति काष्ठं भिद्यते पश्यन्तु काष्ठमिति कर्ता वर्तते ततोपि भिद धातोः कर्मवद् भावेन यक् भवति आत्मनेपदं भवति काष्ठं भिद्यते इति वाक्यं संजायते तथैव अत्रापि किं भवति तपकर्मकः यः तपधातुर्वर्तते तपकर्मकः यः तपधातुर्वर्तते तस्य यः कर्ता स कर्मवद् भवति तस्य कर्ता कर्मवद् भवति यथा वाक्यं कीदृशं वर्तते तत्र तपः तापसः अतप्त तपः तापसः अतप्त तपः तप इत्युक्ते किं भवति उपवासादिकं किं करोति तपस्विनं तापयति न वा तपस्विनम् उपवासादिकं तापयति कष्टं ददाति कस्यचन नियमः वर्तते अहं समयद्वयं गङ्गास्नानं करोमि तेन पीडा भवति न वा शैत्यकाले गङ्गास्नानकरणकाले पीडा तु भवत्येव तद् यत् तपः वर्तते तस्य तत् तपः एव किं करोति तपः तापसः अन्वतप्त इत्युक्ते तापस इति कर्म आसीत् पूर्वं तापसम् अन्वतप्त वाक्यं कर्तृवाच्य कीदृशं वस्तुदृष्ट्या तपः तापसम् अन्वतप्त किन्तु तपः किं संतापितवान् स्वयं तापस एव संतप्तः अभवत् इति भवति न वा तपः न तं संतापयति अपि तु सः स्वयमेव संतप्तः इति तत्र यथा काष्ठं स्वयमेव भिद्यते तथैव तापसः स्वयमेव संतप्तः भवति तापसः स्वयमेव संतप्तः भवति तत्र यः तापसः कर्म आसीत् पूर्वं तपः तापसम् अन्वताप्सित् इति आसीत् तपः तापसम् अन्वताप्सित् किन्तु यद् पूर्वं कर्म तत्रैव कर्तृवद् भावे किं वर्तते कर्मवत् कर्मणा तुल्यक्रियः कर्मस्थक्रियया सह तुल्यक्रियः यः कर्ता वर्तते व्याख्यानम् इदानीं कठिनं भवेत् केवलम् एतत् एव भवन्तः जानन्तु यतः श्वः वयं विचारं करिष्यामः एव तापस इति कर्म आसीत् कर्म तत् कर्म एव किं भवति कर्ता भवति कर्म एव किं भवति कर्ता भवति कर्तरि सति अपि तत्र कर्मवद् भावः जायते वर्तते तत् कर्ता तापस इदानीं कर्ता वर्तते पूर्वमासीत् कर्म इदानीं कर्ता अभवत् तर्हि कर्ता यदि भवति चेत् कर्तृनुसारेण क्रिया भवेत् कर्ता जातः चेत् किं भवेत् कर्तृनुसारेण क्रिया भवेत् किन्तु उक्तं न स कर्ता भवति किन्तु तत्र कर्मवद् भावः भवति कर्तरि सत्यपि तत्र किं भवति कर्मवद् भावः भवति इत्युक्ते
कर्मवाच्ये यथा आत्मनेपदं यक् इत्यादीनि कार्याणि तथैवात्रापि भवति। अतः तब धातोः लुङ्लकारे चिण् भवति, तत्र भवति प्राप्तः भवति चिण् भावकर्मणो सूत्रेण, किन्तु तस्य निषेधः प्रकृतेन सूत्रेण क्रियते। अत्र चिण् न भवति अपितु सिचैव भवति, तस्य च सिचः लुग् भवति। तापसः अन्वतप्त वाक्यं किं सम्पद्यते? तापसः अन्वतप्त। तापस इति कर्म आसीत्, कर्ता अभवत्। कर्तरि सत्यपि कर्मवद् भावेन अत्र किं भवति? कर्मवाच्ये यथा रूपाणि तथैव रूपं जातम् अत्र। अन्यथा तापस अन्वताप्सित् इति रूपं स्यात्। किं रूपं स्यात्? तापस अन्वताप्सित्। किन्तु रूपं कथं जातं? तापस अन्वतप्त इति। ईषत् काठिन्यम् अनुभूतं सर्वैः कदाचन, यावत् अवबुद्धं ज्ञातं तावत् पर्याप्तं। कर्मकर्तृप्रक्रिया सम्यक् बुद्धौ स्थितौ सति अस्य बोधः भविष्यति। सम्प्रति केवलम् अयमेव विचारः कर्तव्यः, अनुतापे अर्थे किं भवति? तपधातोः विहितस्य च्लि प्रत्ययस्य स्थाने चिणादेशः न भवति। अन्वतप्त पापेन, अन्वतप्त पापेन पुरुषः, पुरुषः पापेन संतप्तः कारितः इति कर्मवाच्ये एतादृशं वाक्यं जातं। पूर्वं यद् अहम् उक्तवान् तदेव बुद्धौ स्थापयन्तु। चलामः अग्रे। बोधः जातः न वा? अग्रे गमनस्य न पृच्छामि अहम्। अत्र एव स्थगनं, तस्मिन् विषये अहं न पृच्छन् अस्मि। अग्रे डुदाय दाने धातुर्वर्तते। दा धातुः अग्रे यक् वर्तते। घूमास्था गापा जहाति साम हलि सूत्रेण ईकारादेशः भवति। दीयते दीयेते दीयन्ते, तथैव धीयते धीयेते धीयन्ते। उभयो धात्वोः रूपाणि सह एव इदानीं वयं चालयामः। यतः इतोपि अधिकः धातु, इतोपि अधिकः धातुर्न तथैव भानं न भवेत्। धातुद्वयम् एकसः एव। दा धातुर्वर्तते लिट् लकारे। दादा ददा, एष् प्रत्ययः भवति अग्रे। आतो लोप इति च सूत्रेण आकारस्य लोपः भवति। ददे ददाते दधिरे, दधे दधाते दधिरे। तदनन्तरं वर्तते लुट् लकारः। दा धातुर्वर्तते उपदेशावस्थायाम्, अजन्तः वर्तते। चिन्वद् भावो भवति अत्र। चिन्वद् भावे सति एकं नूतनं कार्यम् अत्र विधीयते। चिणि परे सति आकारान्तस्य धातोः युक् विधानाय सूत्रम् अग्रिमं प्रवर्तते। आतो युक् चिण् कृतोः, आतो युक् चिण् कृतोः। आतः इति षष्ठी विभक्ति एकवचनं, युक् प्रथमा विभक्तिर् एकवचनं, चिण् कृतोः सप्तमी विभक्तेः द्विवचनम्। आकार आदन्तानां युगागमः स्यात्, आदन्तानाम् अङ्गानां युगागमः स्यात्। कदा? चिणि चिण् प्रत्यये परे सति इणिति कृति परे सति, इत्युक्ते इतिणिति कृति प्रत्यये परे सति इत् प्रत्यये परे वर्तते इणित् प्रत्ययः, इणित् कृत् प्रत्यये परे वर्तते अथवा इत् कृत् प्रत्यये परे वर्तते। जानन्ति भवन्तः कश्चन अणित् कृत् प्रत्ययं जानाति? अणिच तु अणिच अपि वर्तते, अणिच अस्ति, अण वर्तते, कृत् अपि अस्ति प्रत्यय, अणित् अपि वर्तते। घञ् इत् कृत् प्रत्यय वर्तते। तथा च चिणि चिण् प्रत्यये परे सति आकारान्तानां धातूनां युकागमः भवति। स्थितिर्वर्तते दा अग्रे ता लुट् लकारस्य। चिन्वत् भावः अत्र जातः, इत्युक्ते चिणि परे सति यथा कार्यं तथैव कार्यम् अत्रापि कर्तव्यं। चिण् परे सति किं कार्यं भवति? आकारान्तस्य धातोः युकागमो, नूतनं कार्यम् आगतम् इदानीम्। आकारान्तस्य धातोः युगागमः भवति। युगागमे सति दाय् किं जातं? दाय्। युक् आगमस्य यकारः अवशिष्यते। आद्यन्तौ टकितौ सूत्रेण अन्तिम अवयवः भवति दाय्। चिन्वद् भावेन स इडागमः भवति। दायिता दायितारौ दायितारः, दायितासे दायितासाथे दायिताद्वे। तथैव धायिता धायितारौ धायितारः, दुधाय धातुः।
यस्मिन् पक्षे चिन्वद् भावः न भवति तस्मिन् पक्षे धातुर्वर्तते दा अग्रे ता धातु अनिट् अस्ति दाता दातारौ दातार धाता धातारौ धातार दायिष्यते दायिष्येते दायिष्यन्ते चिन्वद् भाव पक्षे अन्यथा दास्यते दास्येते दास्यन्ते धायिष्यते धायिष्येते धायिष्यन्ते धास्यते धास्येते धास्यन्ते हाँ लोट लकारे दीयताम दीयेताम दीयन्ताम धीयताम धीयेताम धीयन्ताम अधीयत अधीयेताम अधीयन्त अधीयत अधीयेताम अधीयन्त अत्र ईकारादेश केन सूत्रेण भवन् अस्ति दीयते इति वयं कुर्मः ईकारादेश केन सूत्रेण भवति धातुः तु दा वर्तते हाँ जानाति भवान् ईकारादेश केन सूत्रेण गोपास्ता भूमास्था गापा जहाति सम हलि सूत्रेण ईकारादेश भवति हाँ विधिलिंग लकारे दीयेत दीयेयातां दीयेरन् धीयेत धीयेयातां धीयेरन् आश्रयलिंग लकारः चिन्वद् भाव भवति चिन्वद् भाव पक्षे युकागमः इडागमश्च भवतः दायिशिष्ट दायिशीयास्तां दायिशीरन् धायिशिष्ट धायिशीयास्तां यस्मिन् पक्षे चिन्वद् भाव न भवति दासीष्ट दासीयास्तां दासीरन् धासीष्ट धासीयास्तां लुङ् लकार वर्तते धातुर्वर्तते दा चिण् भावकर्मणोः सूत्रेण चिण् प्रत्यय वर्तते चिण् प्रत्ययस्य ईकारावशिष्टः युकागमः भवति अदायि किं रूपम् अदायि अग्रे सिच् भवति सिचि परे सति चिन्वद् भाव भवति विकल्पेन चिन्वद् भाव पक्षे युकागमः भविष्यति अदायिशाताम् अदायिशत अदायिष्ठाः अदायिशाताम् अदायिध्वम् अदायिध्वम् अदायिषि अदायिष्वहि यस्मिंश्च पक्षे चिन्वद् भाव न भविष्यति धातुर्वर्तते दा अग्रे सिच् आतां दा धातु आकारस्य स्थाने ईकार आदेश विधानाय सूत्रमेकं वर्तते स्थाग्भोरिच्च स्थाग्भोरिच्च स्था धातोः घुसंज्ञकाः च ये धातवः तेषां ह्रस्व इकारान्तादेशः स्यात् सिच्च कित् स्यात् सिच् कित् भवति तेन इकारस्य स्थाने गुणोऽपि न भवति दा इत्यस्य आकारस्य स्थाने किं भवति इकारः इकारे सति अदिशाताम् ज्ञातमेतत् अदिशाताम् अदिशत अदिथाः अदिथाः अत्र किं भवति ह्रस्वादङ्गात् सूत्रेण सिचः लोपः भवति अदिथाः अदिशाथाम् अदिध्वम् अदिशि अदिश्वहि अदिश्महि ग्रहणं भवति न वा एतत् चिन्तनं तु अपेक्षते तथैव कथं दुधाय धातोः अधायि अधायिशाताम् अधायिशत अधायिष्ठाः अधायिशाथाम् अधायिध्वम् अधायिध्वम् अधायिषि अधायिष्वहि यस्मिन् पक्षे चिन्वद् भावो न भवति अधिशातां स्थाघोरिच्च सूत्रणीकारान्तादेशः भवति सूत्रं न पठितवान् भवान् अतः तथैव पश्यति सूत्रं वर्तते एकं स्थाघोरिच्च अनेन सूत्रेण भवति इकारादेशः अधिशाताम् अधिशत अधिथाः अधिशाथाम् अधिध्वम् अधिषि अधिश्वहि अधायिष्यत अधायिष्येताम् अधायिष्यन्त अदायिष्यत अदायिष्येताम् अदायिष्यन्त अदास्यत अदास्येताम् अदास्यन्त अधास्यत अधास्येताम् अधास्यन्त इदानीं समाप्तः धातुद्वयं भज धातुर्वर्तते भञ्ज भञ्ज आमर्दने धातुः भञ्ज आमर्दने धातोः उपधा भूतस्य नकारस्य लोपः भवति अनिदितां हलोपधायाः किंति सूत्रेण भज्यते भज्येते भज्यन्ते भजसेवायां धातुः अपि एतादृशानि एव रूपाणि अत्र भज्यते भज्येते भज्यन्ते कस्य धातोः भञ्ज आमर्दने अस्य धातोः रूपाणि वयम् इदानीं विचारयामः भञ्ज धातुर्वर्तते एष प्रत्यय भञ्ज एष भञ्ज भञ्ज भभञ्ज बभञ्ज बभञ्जे बभञ्जाते बभञ्जिरे बभञ्जिषे बभञ्जाते बभञ्जित्वे अग्रे बभञ्जा बभञ्जीवहे बभञ्जिवे लुट् लकारे धातुर्वर्तते भञ्ज ता भञ्ज ता धात्वानिट् वर्तते जान्ते श्रुत्यज निजिर् अस्ति धात्वानिट् अस्ति इडागमः न भवति
भंज जकारस्य चोः कुः सूत्रेण कुत्वं खरिच सूत्रेण चर्त्वं तदनन्तरं निमित्तापाय नैमित्तिकस्य अपायः नकारः भवति उपधाभूतस्य पुनः स्थाने पुनः पुनः नश्चापदान्तस्य झलि अनुस्वारस्य परस्वर्णः ङ भङ् ता ज्ञातमेतत् किमपि न किमपि अवधारितं कथं भो एतद् बहु शीघ्रतया ग्रहणं कर्तव्यं सम्प्रति भञ्ज् वर्तते ता जकारस्य स्थाने चोः कुः सूत्रेण गकारः तदनन्तरं गकारस्य स्थाने पुनः खरिच सूत्रेण ककारः भय क इति वर्तते किन्तु जकारस्य निमित्तेन अनुस्वारस्य स्थाने य आदेशः पूर्वम् अभवत् भञ्ज् जकारेण किं पूर्वम् आसीत् अनुस्वारस्य स्थाने यकार आदेशः इदानीं तु तस्य स्थाने ककार आदेशः जातः तस्य निमित्तं वर्तते यकारस्य इदानीं भञ्ज् तस्य यकारस्य निमित्तं नष्टम् अतः सः निमित्तापाय नैमित्तिकस्य अपि अपाय यकारः पुनः नकारः भवति पुनः अग्रे वर्तते ककारः नश्चापदान्तस्य झलि सूत्रेण अनुस्वारः अनुस्वारस्य यै परस्वर्णः सूत्रेण इदानीम् अनुस्वारस्य स्थाने परस्वर्णेन कः आदेशः भवति ङ तर्हि भङ् किं जातं भङ् अग्रे ता भङ्क्ता भङ्क्तारो भङ्क्तारः ड्रिट् लकारे भङ्क्षते भङ्क्षेते भङ्क्षन्ते लोट् लकारे भज्जतां भज्येतां भज्जन्ताम् अत्र उपधाभूतस्य नकारस्य लोपः अभज्जत अभज्येताम् अभज्जन्त भज्येत भज्येयातां भज्येरन् आश्रलिङ्ग लकारे भञ्ज शिष्ट भञ्ज शिष्ट जकारस्य चोः कुः खरिच पूर्वतेव नष्टपदान्तस्य जले अनुस्वारस्य परस्वर्ण भङ् भङ् आदेशप्रत्ययोः भङ्शीष्ट भङ्शीयास्तां भङ्शीरन् भङ्शिष्ठाः भङ्शीयास्तां भङ्क्षिध्वं भङ्क्षिवै भङ्क्षिमहि अत्र नूतनानि कार्याणि नैव भवन्ति दशगण लकार का समये यानि कार्याणि तानि एव कार्याणि प्रचलन्ति तत्र तादृशपरिश्रमः न कृतः अतः भवति समस्या भङ्शिष्ट जातम् अग्रे लुङ् लकार वर्तते चिणि प्रत्यय वर्तते चिण् भञ्ज् चिण् प्रत्ययस्य हि अभञ्जी किं रूपं भवति अभञ्जी अग्रे सिच् वर्तते अभङ्क्षाताम् चोः कुः खरिच नष्टपदान्तस्य जलि अनुस्वारस्य परस्वर्ण अभङ्क्षाताम् अभङ्क्षत अभङ्क्थाः अभङ्क्षाताम् अभङ्क्ष्वम् अभङ्क्षि अभङ्क्ष्वहि अभङ्क्ष्महि अत्र सर्वेषां रूपाणां सिद्धिः कर्तव्या अहम् उक्तवान् वारं वारं भावकर्मवाच्ये यदि यानि रूपाणि वर्तन्ते वा ये धातवः तेषां विचारः यदि भवति सम्यक् तर्हि अनन्तरं कुत्रापि समस्या न जायते कुत्रापि अत्रैव शैथिल्यं भवद्भिः स्थाप्यते चेत् समस्या तु भविष्यति एव अभञ्जी अभङ्क्षाताम् अभङ्क्षत अभङ्क्षत अभङ्क्षेताम् अभङ्क्षन्त अभवत् लुङ् लकारः अग्रे अत्र एकं सूत्रं भञ्ज धातोः चिणि परे सति विकल्पेन नकारलोपविधानाय सूत्रमासीत् भञ्जेश्च चिणि भञ्जेः षष्ठीविभक्ते एकवचनं च अव्ययं चिणि चिणि वर्तते सप्तमे यहाँ एकवचनं चिणि चिणि नास्ति चिणु प्रत्ययः वर्तते तस्मिन् परे सति भञ्ज धातोः नकारस्य विकल्पेन लोपः भवति अतः तत्र रूपद्वयम् उपधाभूतस्य नकारस्य लोपे सति अभज चिण् प्रत्ययस्य इकारः अतः उपधायाः सूत्रेण वृद्धिर्भवति अभाजी एकं रूपम् अभाजी अपरं रूपम् अभजी अग्रिमाणां रूपाणां वयं विचारं कृतवन्तः अन्तिमः धातुर्वर्तते डुलभश् प्राप्तौ डुलभश् प्राप्तौ लभ लभ्यते लभ्येते लभ्यन्ते चिन्वद् भाव तो आगे होता है ना नहीं कथं भवेत् तत्र उपदेश अवस्थायाम् अयं धातु अजन्तः वर्तते वा लभ लभ्यते लभ्येते लभ्यन्ते लिट् लकारे लभ लभ ललभ अतः एक हल मध्येन आदेशादेः
लिटि लेभे भाते गतिं धात्रिजितां ततोऽन्यं कं वा दयालुं शरणं व्रजेम लेभे लेभाते लेभे लुट लकारे लब्धा लब्धारो लब्धार लभता चषस्थोर धोधः सूत्रेण तकारस्य स्थाने धकारः भवति झलां झसि लब्धा लब्धारो लब्धारः लप्स्यते लप्स्यते लप्स्यन्ते लभ्यतां लभ्येतां लभ्यन्ताम् अलभ्यत अलभ्येताम् अलभ्यन्त लभ्येत लभ्येयातां लभ्येरन् लप्सीष्ट लप्स्यास्तां लप्सीरन् हा लुङ् लकारः वर्तते लुङ् लकारस्य एकवचने चिण् प्रत्यय आगच्छति तत्र लभ धातोः विकल्पेन नुमागम विधानाय सूत्रमग्रिमं प्रवर्तते पूर्वं नुम् आसीत् नकार आसीत् तस्य विकल्पेन लोपः कृतः वञ्ज धातोः उपधाभूतस्य नकारस्य लोपः कृतः अत्र उपधायां नकारः न वर्तते किन्तु विधीयते लभ धातोः चिनि परे सति किं भवति विकल्पेन नुमागम विधानाय सूत्रं प्रवर्तते विभाषा चिण्णमुलोः विभाषा प्रथमायाः एकवचनं चिण्णमुलोः सप्तम्याः द्विवचनं लभेर्नुमागमो वा स्यात् लभ धातुः नुमागमो वा स्यात् नुमागम विकल्पेन भवति चिणि परे सति चिण् अथवा नमुल प्रत्यय परे सति नमुल प्रत्यय से सम्प्रति विचार न कर्तव्यः भवति स लम्भं लम्भं लाभं लाभं स्मारं स्मारं नमति शिवं वारं वारं स्मरणं कृत्वा नमुल प्रत्ययः तस्य विचारं मा कुर्वन्तु चिण् प्रत्यये परे सति किं भवति लभ धातोः विकल्पेन नुमागमः भवति विदचोन्त्यात् परः अन्तिम अचः परे भवति लभ धातोः अकारात् अनन्तरः भवति नुमागमः नष्टापदान्तस्य झलि अनुस्वारस्यै परस्य वर्णेन तत्र मकारः भवति लम्भ लम्भ अग्रे वर्तते चिण् अलम्भी किं रूपं भवति नुमागमपक्षे अलम्भी यस्मिंश्च पक्षे नुमागमो न भवति तस्मिन् पक्षे अलाभी लभ इ अत उपधाया सूत्रेण वृद्धिर्भवति अलाभी अलम्भी अलाभी अग्रे आताम् अलभ सिच् आताम् खरिच सूत्रेण भकारस्य स्थाने पकारः भवति अलप्साताम् अलप्सत अलब्धाः सिचः लोपः भवति जलो जलि सूत्रेण अलब्धाः अलप्साथाम् अलब्ध्वम् अलप्सि अलप्स्वहि अलप्स्महि अभवत् अद्य सम्यक् चिन्तनं कुर्वन्तु अन्यथा शीघ्रमेव वैराग्यं भविष्यति अलब्ध अलप्साताम् अलप्सत लृङ्लकारे अलप्स्यत अलप्सेताम् अलप्स्यन्त अलप्स्यथाः अलप्सेथाम् अलप्स्यध्वम् अलप्से अलप्स्यावहि इति भावकर्म प्रक्रिया। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।